Shri Gurubhyo Namaha. In this video we are going to recite Navagraha Kavacham. Shiro me pato martando kapalam rohini patih mukhamangara kahpatu kanthascha shashinandanah buddhim jivas sadapata hridayam bhrugunandanah jatharam chashanih patu jihvam meditinandanah पादौ केतु सदा पातु वारा सर्वांगमेव च तिथयोष्टौ दिशः पां तु नक्षत्राणि वपुः सदा अंसौ राशिः सदा पातु योगाश्च स्थैर्यमेव च गुह्यं लिंगं सदा पां तु सर्वे ग्रहा शुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेत् ध्रुवम् येतां रक्षां पठेद्यस्तु भक्त्या सप्रयतः सुधीः सचिरायुः सुखी पुत्री रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात् दारार्थी लभते भार्यां सुरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चांतरिक्षे कारागारे विशेषतः यक्करे धारये नित्यं भयं तस्य न विद्यते ब्रह्महत्या सुरापानं स्तेयं गुर्वं गणागमः सर्वपापैः प्रमुच्येत कवचस्य च धारणात् नारी वाम भुजे धृत्वा सुखैश्वर्य समन्विता काकवंध्या जन्मवंध्या मृतवत्सा चया भवेत् बह्वपत्या जीववत्सा कवचस्य प्रसादतः